श्री आञ्जनेय नवरत्नमाला स्तोत्रं माणिक्यं ततो रावणनीताया सीताया शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पथि मुत्यं यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव स्मृतिर्मतिर्धृतिर्दाक्ष्यं सकर्मसु न सीदति प्रवालम् अनिर्वेदः श्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः मरकतं नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः पुष्यरागं प्रियान्न सम्भवेत् दुःखम् अप्रियादधिकं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनां हीरकं रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे इन्द्रनीलं जयत्यतिबलो रामो लक्ष्मणश्च महाबलः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः गोमेदकं यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितं तपः यदि वास्त्येकपत्नीत्वं शीतो भव हनूमतः वैदूर्यं निवृत्तवनवासं तं त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम्।